योगलोकं प्रविशन्तु। मंत्रः। संगच्छध्वं संवदध्वं संवो मनांसि जानता देवा भागं यथा पूर्वे संज्ञानाना उपासते संज्ञानाना उपासते संज्ञानाना उपासते आगच्छन्तु। सम्प्रति वयं योग साधनायाः अभ्यासं सूक्ष्म व्यायामेन साकं कुर्मः। एवं करणेन शरीरे सूक्ष्म रूपेण रक्त संचारः विवर्धते। ग्रीवायाः व्यायामः। पुरः पृष्ठे च ग्रीवायाः अवनमनम्। पूर्वावधानानि। तीव्रौ सर्वाइकल स्पॉन्डिलाइटिस वा रोगः अस्ति चेत् तदा एनं व्यायामं न कुर्यात्। समस्थितौ उत्तिष्ठेत्। पादयोः मध्ये 2-3 इंच पर्यन्तम् अन्तरालं सन्धारयेत्। हस्तौ शरीरस्य कक्षे ऋजु स्थापयेत्। अधुना हस्तौ कटौ सन्धारयेत्। श्वासं निष्कासयन् शिरं शनैः शनैः पुरः अवनमयेत् तथा चिबुकेन वक्षस्थलं स्प्रष्टुं प्रयतेत। श्वासम् अन्तः आददन् शिरं सामान्य स्थितौ आनयेत्। श्वासं निष्कासयन् शिरं शनैः शनैः सहजतया पृष्ठं प्रति सन्नयेत्। शिरं सामान्य स्थितौ आनयेत्। इदमेकं चक्रमस्ति। पुनरेकवारम् आवर्तयेत्। वामं दक्षिणं च भागं प्रति ग्रीवायाः अवनमनं। पूर्वावधानम्। एनमभ्यासं क्षमतानुसारं कर्तुं प्रयतेत। श्वासं निष्कासयन् शिरं शनैः दक्षिणभागम् अवनमयेत्। स्कन्धोत्थापनं विनैव करणं स्कन्धस्य निकटं यथाशक्यं सन्नयेत्। वामभागे किञ्चित् तीव्रत्वम् अनुभवेत्। श्वासम् अन्तः आददन् शिरं सामान्य स्थितौ आनयेत्। श्वासं निष्कासयन् शिरं वामभागम् अवनमयेत्। दक्षिण भागे किंचित तीव्रत्वम् अनुभवेत्। श्वासम् अन्तः आददन् शिरं पुनः सामान्य स्थितौ आनयेत्। इदमेकं चक्रमस्ति। पुनरेकवारम् आवर्तयेत्। ग्रीवां दक्षिणं वामं च भागं प्रति विपरिवर्तयेत्। पूर्वावधानम्। ग्रीवां नैव संक्षोभयेत्। शिरः सामान्य स्थाने एव स्थापयन्तु। निःश्वसन् शनैः शनैः शिरः दक्षिणतः कृत्वा हनुः स्कन्धेन सह पंक्तिबद्धः भवेत्। श्वासम् अन्तः आददन् शिरः सामान्य स्थाने प्रत्यानयन्तु। निःश्वसन् शिरः वामभागं प्रति विपरिवर्तयन्तु। दक्षिण पार्श्वे तीव्रताम् अनुभवन्तु। श्वासम् अन्तः आददन् शिरः सामान्य स्थाने प्रत्यानयन्तु। इदमेकं चक्रमस्ति। एतत् एकवारं पुनः आवर्तयन्तु।
ग्रीवायाः गोलाकारेण आवर्तनं, पूर्वावधानं, ग्रीवावेदना, सर्वाइकल स्पॉन्डिलाइटिस चाभ्यां पीडिता जनाः एनां क्रियाम् अवधानेन कुर्वन्तु। निश्वासं कुर्वन् शिरः अग्रे अवनमयेत्, चिबुकं वक्षस्थलेन स्प्रष्टुं प्रयतेरन्, श्वासम् अन्तः आददन् शनैः शनैः शिरः घटिका सूच्यादिशि परिभ्रामयन्तु, निश्वासं कुर्वन् शिरः प्रत्यानयन्तु। इदमेकं चक्रमस्ति, एतत् एकवारं पुनः आवर्तयन्तु। अधुना शिरः घटिका सूच्याः विपरीत दिशि परिभ्रामयन्तु, श्वासम् अन्तः आददन् शिरः पृष्ठं सन्नयन्तु, पुनश्च निश्वासं कुर्वन् सामान्य स्थाने प्रत्यागच्छन्तु। इदमेकं चक्रमस्ति, एतत् एकवारं पुनः आवर्तयन्तु। श्वासम् अन्तः आददन् शिरः सामान्य स्थाने प्रत्यानयन्तु, निःश्वसन् हस्तौ अधः आनयन्तु, विश्रामं कुर्वन्तु। स्कन्ध संचालनं, स्कन्धस्य भुजयोः च संचालनं, पूर्वावधानं। स्कन्धस्य जाड्येन पीडितः जनः क्रियामेनाम् अवधानपुरस्सरं कुर्यात्। समस्थित्या आरभ्यताम्, पादयोः मध्ये 2 तः 3 इंच पर्यन्तम् अन्तरालं सन्धारयेत्। हस्तौ शिरस्य पार्श्वे ऋजु एव स्थापयतु, हस्ताङ्गुलयः मिलिताः स्युः, तथा च भूमेः दिशि च भवेयुः। श्वसन् बाहुद्वयं पार्श्वाभ्याम् आरभ्य शिरसः उपरि उत्थापयेत्, करतलौ बहिर्मुखौ स्याताम्। निश्वासं कुर्वन् हस्तौ अधः आनयन्तु। इदमेकं चक्रमस्ति, एतत् एकवारं पुनः आवर्तयन्तु। स्कन्ध चक्रम ऋजुतया उत्तिष्ठतु, श्वासम् अन्तः आददन् बाहुद्वयं स्कन्धस्य दिशि अतिर्यक् उत्थापयेत्, कूर्पराभ्यां च आवर्तयेत्। उभयहस्तयोः अङ्गुलीः स्कन्धयोः स्थापयन्तु, वक्षस्थलस्य पुरतः कूर्परौ स्पर्शं कर्तुं प्रयतेरन्, कूर्परौ स्कन्धौ च वृत्तगत्या परिभ्रामयन्तु। इदमेकं चक्रमस्ति, एतत् एकवारं पुनः आवर्तयन्तु। श्वसन हस्तौ उपरि नयन्तु, निःश्वसन् च अधः आनयन्तु। क्रियामेनां विपरीत दिशि 2 वारम् आवर्तयेत्। श्वसन् हस्तौ ऊर्ध्वं नयन्तु, निःश्वसन् च अधः आनयन्तु। अधुना श्वासम् अन्तः आददन् कूर्परौ पार्श्वयोः आनयन्तु। निःश्वसन् हस्तौ पुनः अधः आनयन्तु, विश्रामं च कुर्वन्तु। कटिचालनं, कटिबल विकासकं, पूर्वावधानं। कशेरुक विकारेषु सत्सु सम्यक् मार्गदर्शने एव एतत् आसनं कुर्वन्तु। समस्थितितः आरम्भं कुर्वन् पादयोः 1 फुटमितम् अन्तरालं धारयन्तु। बाहुद्वयं वक्षस्थलस्तरं यावत् उत्थापयन्तु, करतलद्वयं परस्परं सम्मुखं कृत्वा बाहुः समानान्तरं स्थापयन्तु। निःश्वसन् शरीरं दक्षिणभागं प्रति परिभ्रामयन्तु, वामहस्तं दक्षिणस्कन्धस्य समीपम् आनयन्तु। श्वसन् प्रत्यागच्छन्तु, निःश्वसन् श्रोणिं परिभ्रामयन्तु, पृष्ठं च वामभागे आवर्तयन्तु। श्वसन् प्रत्यागच्छन्तु। इदमेकं चक्रमस्ति, एतत् एकवारं पुनः आवर्तयन्तु। निःश्वसन् शनैः शनैः बाहुः सामान्य स्थाने प्रत्यानयन्तु, पादौ च संयोजयन्तु, विश्रामं कुर्वन्तु। जानुसञ्चालनं, पूर्वावधानं। यदि भवन्तः आर्थराइटिस् स्थूलतया वा पीडिताः सन्ति तर्हि एतत् कार्यम् अवधानपूर्वकं कुर्वन्तु। समस्थितितः आरम्भं कुर्वन् पादयोः 1 फुटमितम् अन्तरालं धारयन्तु। श्वसन् भुजौ स्कन्धस्य स्तरं यावत् आनयन्तु, करतलद्वयं च अधःवर्ते स्थापयन्तु। निःश्वसन् जानुनी अवनमय्य शरीरं च अर्धोपवेशनस्थितौ आनयन्तु। अन्तिमस्थितौ बाहुद्वयम् ऊरुद्वयं च भूमौ समानान्तरस्थितौ स्याताम्। श्वसन् प्रत्यागच्छन्तु। इदमेकं चक्रमस्ति, एतत् एकवारं पुनः आवर्तयन्तु। श्वसन् प्रत्यागच्छन्तु, निःश्वसन् शनैः शनैः प्रत्यानयन्तु, पादौ च संयोजयन्तु, विश्रामं कुर्वन्तु। आगम्यतां साम्प्रतं योगासनानि प्रति अग्रे सरेम।
उत्थाय विधीयमानानि आसनानि। तालासनम। तालम नाम एकः वृक्षः। पूर्वावधानम। ये जनाः आर्थराइटिस, वेरिकोज वा घूर्णन समस्यया पीडिताः सन्ति तैः आसनमिदं न कर्तव्यम्। ऋजुतया उत्थिताः भवन्तु। पादौ अन्योन्यं 2 इंच मितान्तरालेन स्थापयेत्। हस्तौ शरीरस्य पार्श्वे स्थापयन्तु। श्वासम् अन्तः सन्नयेत् तथा स्वीय बाहु उपरि उत्थापयन्तः स्कन्धयोः समवर्तिनौ विधेयौ। अंगुल्याः परस्परं दृढतया संयोज्य निःश्वसन् मणिबन्धान् बहिः विवर्तयेत्। साम्प्रतं श्वसन् भुजौ शिरसः उपरि नयन्तु। पादान्तभागौ भूमितः उपरि उत्थापयेत्। अंगुष्ठाभ्यां च सन्तोलनं सन्धारयेत्। अस्यामेव स्थितौ 3 तः 5 श्वासमितं कालं यावत् शारीरिक जागरूकतया संतिष्ठेत्। पार्ष्णिम् अधः आनयन्तु। अंगुलीः उद्घाटयन्तु। निःश्वासं च कुर्वन्तु। निःश्वासं कृत्वा बाहुः अधः आनयन् समस्थितौ च प्रत्यागच्छन्तु। विश्रामं कुर्वन्तु। पादहस्तासनः। पद इत्यर्थः पादः, हस्त इत्यस्यार्थः करः। पूर्वावधानम्। हृदय मेरुदण्ड मोतियाबिन्द कारणात् पीडितः जनः एतत् व्यायामं न कुर्यात्। समस्थितितः आरभ्य पादद्वयस्य मध्ये 2 इंच मितम् अन्तरालं सन्धार्य उत्तिष्ठन्तु। शनैः शनैः श्वासम् अन्तः आदद्यात्। स्वीय बाहु च समन्ततः उपरि उत्थापयेत्। शरीरं कटेः उपरि भागं प्रति आकर्षयेत्। श्वासं निस्सारयेत् तथा पुरस्तात् तावदवधि नमेत् यावदवधि पूर्णं हस्ततलं पृथ्वीं नैव स्पृशेत्। एनाम् अन्तिमां स्थितिं 10 तः 30 सेकेण्ड् कालं यावत् सन्धारयेत्। एनाम् अन्तिमां स्थितिं 3 तः 5 श्वासमितं कालं यावत् सन्धारयेत्। ये जनाः पृष्ठावरोध समस्यावन्तः तैः स्वीय क्षमतानुरूपं सन्नमनीयम्। साम्प्रतम् अन्तः श्वसेत्। शनैः शनैः अतिर्यक् स्थितौ सन्तिष्ठेत्। अपि च बाहु शिरसः उपरि नीत्वा सङ्कर्षयेत्। निःश्वसेत् तथा शनैः प्रक्रियाः विपरीतक्रमेण कुर्वन् प्रारम्भिक स्थितौ आगच्छेत्। विश्रम्यताम्। अर्धचक्रासनम्। अर्धः अर्थात् समांशः, चक्रम अर्थात् रथांगम। पूर्वावधानम्। घूर्णन हृदय संबद्ध समस्यायाम् एतत् आसनं न कुर्वन्तु। समस्थितितः आरभ्य पादद्वयस्य मध्ये 2 इंच मितम् अन्तरालं सन्धार्य उत्तिष्ठन्तु। पृष्ठाय कटेः साहाय्यम् आदद्यात्। निःश्वसेत्। शिरं पश्चभागे अवनमयेत्। ग्रीवायाः मांसकोशिकाः आकर्षयेत् तथा क्रोडरज्जोः अधःभागात् पश्चभागं प्रति सन्नमेत्। सामान्यतया श्वसन् विश्रम्यताम्। अस्यां स्थितौ 3 तः 5 श्वासमितं कालं सन्तिष्ठेत्। श्वासं निस्सारयन् प्रत्यागच्छेत्। अन्तः श्वसेत्। शनैः शनैः च प्रत्यागच्छेत्। विश्रम्यताम्। त्रिकोणासनम्। त्रिकोण इत्यर्थः त्रिभुजः। पूर्वावधानम्। स्लिप डिस्क, साइटिका इत्यनयोः उदरस्य च शल्यचिकित्सानन्तरं नेदम् आसनम् अभ्यसनीयम्। समस्थितितः आरभ्य पादद्वयस्य मध्ये 2 इंच मितम् अन्तरालं सन्धार्य उत्तिष्ठन्तु। श्वसन्तः हस्तद्वयं स्कन्धस्य समन्ततः उत्थापयेत्। करतलौ च बहिः आकर्षयेत्। दक्षिणपादं दक्षिणभागं प्रति आवर्तयेत्। श्वसन्तः शनैः शनैः दक्षिणं प्रति अवनमेत्। दक्षिणहस्तं दक्षिणपादस्य पश्चात् स्थापयेत्। शिरः उपरि आवर्तयेत् तथा च वामहस्तस्य मध्यमाङ्गुलिं पश्येत्। वामहस्तं दक्षिणहस्तस्य समन्ततः स्थापयेत्। अस्यां स्थितौ 3 तः 5 श्वासपर्यन्तं शारीरिक जागरूकतया सन्तिष्ठेत्। शनैः शनैः श्वासम् अन्तः आदद्यात्। दक्षिणपादं प्रत्यावर्तयेत्। आसनमिदं वामपक्षतः अपि आवर्तयेत्। वामपादं वामं प्रति आवर्तयेत्। निःश्वसन् शनैः शनैः वामपक्षं प्रति नमेत्। निःश्वसन् शनैः शनैः वामपक्षम् अवनमयेत्। वामहस्तं वामपादस्य पश्चात् स्थापयेत्। शिरसः उपरि आवर्तयेत्। दक्षिणहस्तस्य मध्यमाङ्गुलिम् अवलोकयेत्। अस्यां स्थितौ 3 तः 5 श्वासपर्यन्तं शारीरिक जागरूकतया सन्तिष्ठेत्। श्वासं गृहीत्वा शनैः शनैः प्रत्यागच्छेत्।
अधुना वामपादं प्रत्यावर्तयेत्। निःश्वसन् हस्तयोः अधः आनयेत्, पादौ च संयोजयेत्। प्रारंभिक स्थितौ प्रत्यागच्छेत्, विश्रम्यताम्। भद्रासनम। भद्रम अर्थात दृढ़म शुभम वा। पूर्वावधानम। सत्याम विकटायाम अर्थराइटिस साइटिका समस्यायाम अस्य अभ्यासो नैव विधेयः। विश्रामासनात् आरभेत। कटये हस्तयो साहाय्यं दद्यात्। पादौ अग्रतः विस्तार्य ऋजुरीत्या उपविशेत्। शरीराय पूर्ण विश्रमं दद्यात्। कटिं ऋजु कृत्वा पादयोः संयोजनं कुर्यात्। हस्तौ च नितंबयोः पार्श्वे आनयेत्, अपि च करतलौ भूमौ स्थापयेत्। इदं दण्डासनम्। साम्प्रतं स्वीयपादयोः तलभागं युगपत् स्थापयेत्। निःश्वसेत् तथा स्वीयहस्तौ पादाङ्गुष्ठाभ्यां दृढतया संयोजयेत्। स्वीयपादान्तं यथासम्भवं मूलाधारं निकषा समानयेत्। एषा अन्तिमा स्थितिः अस्ति। अस्यां स्थितौ 3 to 5 श्वासमितं कालं यावत् शारीरिक जागरूकतया संतिष्ठेत्। कटिं हस्ताभ्याम् आश्रयेत्, सम्प्रति स्वपादौ आकर्षयेत्, विश्रामावस्थायां च आगच्छेत्। वज्रासनम्। वज्र इत्यस्य अर्थः कठोरः। पूर्वावधानम्। जानुवेदनया वा नुपूरक्षतेन पीडिता जनाः एतत् आसनं न कुर्वन्तु। वज्रासनेन आरभेत। पृष्ठं ऋजुं कृत्वा पादौ अग्रे संयोज्य उपविशन्तु। हस्तौ नितंब समीपम् आनयन् करतलौ भूमौ स्थापयन्तु। इति दण्डासनम्। जानुतः दक्षिणपादं विपरिवर्त्य दक्षिणनितंबस्य अधः पादाङ्गुलीः निपीड्य उपविशन्तु। तथा वामपादं विपरिवर्त्य नितंबस्य अधः स्थापयन्तु। पादौ यथा पादाङ्गुष्ठौ सम्बद्धौ तिष्ठेतां तथा स्थापयन्तु। पादाङ्गुष्ठयोः पार्ष्ण्योः च मध्ये नितंबं स्थापयन्तु। जान्वोः उपरि हस्तौ स्थापयन्तु। पृष्ठं ऋजुं कुर्वन्तु। सम्मुखं ध्यानं केन्द्रितं करोतु अथवा नेत्राणि निमीलितानि कुर्वन्तु। अस्यां स्थितौ 3 to 5 श्वासान् यावत् शरीरस्य जागरूकतया सह सततं तिष्ठन्तु। आरम्भस्थितिं प्रत्यागच्छन् दक्षिणभागं नत्वा वामपादं बहिः निष्कास्य ऋजुं कुर्वन्तु। तथैव स्वीयं दक्षिणपादं ऋजुं कुर्वन् सामान्यस्थितिं प्रत्यागच्छन्तु। विश्रम्यताम्। अर्ध उष्ट्रासनम्। उष्ट्र शब्दस्य क्रमेलकः इत्यर्थः। पूर्वावधानम्। हर्निया रोगेण पीडिता जनाः एतत् आसनं न कुर्वन्तु। विश्रामावस्थातः आरभेत। कटिं ऋजुं कृत्वा पादौ अग्रे स्थापयित्वा संयोजयन्तु। स्वकरतलौ भूमौ स्थापयन्तु। अङ्गुलयः सम्मुखं स्युः। इदं दण्डासनम् अस्ति। जानु दक्षिणपादेन आवर्तयेत्, तथा च दक्षिणनितंबस्य अधः निपीड्य उपविशन्तु। तथैव वामपादम् अपि आवर्त्य वामनितंबस्य अधः कृत्वा स्थापयन्तु। जान्वोः उपरि हस्तौ स्थापयन्तु। जानुनी आधृत्य उत्तिष्ठन्तु। हस्तौ नितंबयोः उपरि स्थापयन्तु। अङ्गुलयः अधमुखाः भवन्तु। कूर्परौ समानान्तरं स्थापयन्तु। निःश्वासं कृत्वा शिरः पृष्ठतः तिर्यक् कृत्वा ग्रीवायां च तीव्रताम् अनुभवन्तु। निःश्वासं कृत्वा कटिप्रदेशात् यथाशक्ति पृष्ठतः नमन्तु। उरुं ऋजुं स्थापयन्तु। अस्यां स्थितौ 3 to 5 श्वासान् यावत् शरीरस्य जागरूकतया सह सततं तिष्ठन्तु। निःश्वसन् पुनः वज्रासनं प्रत्यागच्छन्तु। आरम्भस्थानं प्रत्यागच्छन् दक्षिणभागे नमन् वामपादं बहिः निष्कास्य ऋजुं कुर्वन्तु। तथा च दक्षिणपादं ऋजुं कृत्वा सामान्यस्थितौ प्रत्यागच्छन्तु। विश्रम्यताम्। उष्ट्रासनम्।
उष्ट्रः इति शब्दस्य अर्थः क्रमेलकः। पूर्वावधानम् हर्निया रोगेण पीडितः जनः आसनमिदं नैव कुर्यात्। विश्रामावस्थया आरभेत। कटिं ऋजु स्थापयित्वा पादौ अग्रे कृत्य संयोजनीयौ। करतलौ भूमौ उपरि स्थापयेत्। अंगुलयश्च समन्तात् स्युः। इदं दण्डासनम्। दक्षिणपादं जानुना आवर्तयेत्। करतलौ दक्षिणनितम्बात् अधः निपीड्य उपविशेत्। एवं प्रकारेण वामपादम् अपि आवर्तयेत्। वाम नितम्बात् अधः स्थापयेत्। हस्तौ जान्वोः उपरि स्थापयेत्। जान्वोः उपरि उत्तिष्ठेत्। जान्वोः करतलयोश्च मध्ये किञ्चित् इंचमितम् अन्तरालं स्थापयेत्। निःश्वसन् विनेव ग्रीवाम् आहत्य शिरः पश्चात् अवनमयेत्। निःश्वसन् च दक्षिणकरतलं दक्षिणपार्श्वौ स्थापयेत्। अपि च वामकरतलं वामपार्श्वौ संस्थापयेत्। पूर्णशरीरस्य भारः भुजयोः पादयोः च स्यात्। अस्यां स्थितौ 3-5 श्वासपर्यन्तं शारीरिक जागरूकतया संतिष्ठेत्। श्वासम् आददन् जान्वोः उपरि उत्तिष्ठेत्। श्वासं निष्कास्य वज्रासने पुनः प्रत्यागच्छेत्। प्रारंभिक स्थितौ प्रत्यावर्तयन्तः दक्षिणं प्रति नमन्तः वामपादं निष्कास्य ऋजुं कुर्यात्। एवं प्रकारेण दक्षिणपैरं ऋजुं कृत्वा सामान्य स्थितौ प्रत्यावर्तयेत्। विश्रम्यताम्। शशकासनम्। शशकस्य अर्थः भवति शशः। पूर्वावधानम् जानु संबद्ध समस्याभिः ऑस्टिरियो आर्थराइटिस रोगेण पीडितः जनः एतत् आसनं न कुर्यात्। विश्रामावस्थातः आरभ्यताम्। कटिं ऋजुं स्थापयन्तु। पादौ एकत्र पुरतः कृत्वा उपविशन्तु। अंजलिं भूमौ कृत्वा अंगुलयः अग्रे मुखाः कुर्वन्तु। इदं दण्डासनमस्ति। दक्षिणपादं जानुना आवर्त्य दक्षिणनितम्बस्य अधः पादाङ्गुलीः निपीड्य उपविशन्तु। तथैव वामपादमपि आवर्त्य वामनितम्बस्य अधः स्थापयन्तु। जान्वोः उपरि हस्तौ स्थापयित्वा निःश्वसन्तु। जानुद्वयं प्रसारयन्तु। जान्वोः मध्ये करतलौ स्थापयन्तु। निःश्वसन्तः कूर्चातः अग्रे अवनमन्तु। तथा च हनुना भूमिं स्पृशन्तु। बाहू समानान्तरं स्थापयन्तु। 3-5 श्वासान् यावत् शरीरस्य जागरूकतया सह अस्यामेव स्थितौ तिष्ठन्तु। निःश्वसन्तः उपरि प्रत्यागच्छन्तु। जानुनी संयोजयन्तु। आरंभ स्थितिं प्रत्यागत्य दक्षिणे नमन्तः वामपादं बहिः निष्कास्य ऋजुं कुर्वन्तु। तथैव स्वीयं दक्षिणपादं ऋजुं कृत्वा सामान्य स्थितौ प्रत्यागच्छन्तु। विश्रम्यताम्। उत्तान मंडूकासनम। उत्तानम अर्थात उद्धृतम, मंडूकः अर्थात दर्दुरः। पूर्वावधानम अस्थि ग्रंथि पीडिताः जनाः जानुभ्यां नोपविष्टाः भवेयुः। विश्रामावस्थातः आरभ्यताम्। कटिं ऋजुं कृत्वा पादौ अग्रे संयोज्य उपविशन्तु। अंगुलीः अग्रे कृत्वा भूमौ स्थापयन्तु। करतलौ एतत् दण्डासनमस्ति। दक्षिणपादं जानुना आवर्त्य दक्षिणनितम्बस्य च अधः पादाङ्गुलीः निपीड्य उपविशन्तु। तथैव वामपादमपि आवर्त्य वामनितम्बस्य अधः स्थापयन्तु। जान्वोः उपरि हस्तौ स्थापयन्तु। जानुद्वयं प्रसारयन्तु। निःश्वसन्तु च। हस्तौ शिरसः उपरि नयन्तु। निःश्वसन्तः कूर्पराभ्यां तौ आवर्त्य दक्षिणकरतलं वामस्कन्धे वामकरतलं दक्षिणस्कन्धे च स्थापयन्तु। अस्यां स्थितौ 3-5 श्वासपर्यन्तं शरीरस्य जागरूकतया सह संतिष्ठन्तु। अधुना निःश्वसन्तु। हस्तौ उपरि उत्थापयन्तु। निःश्वसन्तु। हस्तौ अधः आनयन्तु। जानुनी च संयोजयन्तु। आरम्भस्थितौ प्रत्यागच्छन्तः दक्षिणे नमन्तः च वामपादं बहिः निष्कास्य ऋजुं कुर्वन्तु। तथैव स्वीयं दक्षिणपादं ऋजुं कृत्वा सामान्य स्थितौ प्रत्यागच्छन्तु। विश्रम्यताम्। वक्रासनम्। वक्रः इत्यर्थः अस्ति कुञ्चितः। पूर्वावधानम् अतिशयेन पृष्ठवेदनया वा मेरुदण्डविकारेण वा पीडिताः जनाः एतत् व्यायामं न कुर्वन्तु। विश्रामावस्थातः कटिं ऋजुं कृत्वा पादौ अग्रे संयोज्य उपविशन्तु।
दक्षिणपादम् आवर्तयन्तः दक्षिणकरतलं जानुना सह संस्थापयन्तु। दक्षिणहस्तं शरीरस्य पृष्ठे स्थापयन्तु। वामहस्तं दक्षिणपादं प्रति आनयन्तः वामकरतलं दक्षिणकरतलेन सह स्थापयन्तु। निःश्वासं कुर्वन्तु। कटिं ऋजुं कुर्वन्तु। निःश्वसन्तः स्वशरीरं शिरः च दक्षिणतः आवर्तयन्तु। अस्यां स्थितौ 3 5 श्वासपर्यन्तं सन्तिष्ठन्तु। निःश्वसन्तः प्रत्यागच्छन्तु। एतत् आसनम् अपरतः पुनरावर्तयन्तु। वामपादम् आवर्तयन्तः वामकरतलं दक्षिणजानुना सह स्थापयन्तु। वामहस्तं शरीरस्य पृष्ठे स्थापयन्तु। दक्षिणहस्तं वामपादं प्रति आनयन्तः दक्षिणकरतलं वामकरतलेन सह स्थापयन्तु। निःश्वासं कृत्वा कटिं ऋजुं कुर्वन्तु। निःश्वसन्तः स्वशरीरं शिरः च वामभागं प्रति आवर्तयन्तु। अस्यां स्थितौ 3 5 श्वासपर्यन्तं तिष्ठन्तु। निःश्वासं गृहीत्वा पुनः आरम्भस्थितौ प्रत्यागच्छन्तु। विश्रामं कुर्वन्तु। मकरासनम। मकरः अर्थात शिशुमारः। पूर्वावधानम। गर्भावस्थायां स्कंध जड़तायां वा एतत् आसनं न कर्तव्यम्। वज्रासनेन आरभेत। सर्वप्रथमम् उदराधारेण शयनं कृत्वा पादौ संयोजयन्तु। पादाङ्गुलीः बहिः स्थापयन्तु। चिबुकं भूमौ स्थापयन्तु। हस्तौ अग्रे आकर्षयन्तु। पादौ परस्परं दूरं प्रसारयन्तु। पादाङ्गुलीः बहिर्मुखाः कुर्वन्तु। कुर्परौ आवर्त्य चिबुकं हस्ते एव स्थापयन्तु। शिरः वामभागं प्रति आवर्तयन्तु। हस्तयोः च स्थापयन्तु। स्वीयनेत्राणि निमील्य स्थापयन्तु। सम्पूर्ण शरीरं विश्रामयन्तु। अस्याम् अन्तिमस्थितौ शरीरस्य जागरूकतया सह 3 5 श्वासपर्यन्तं सन्तिष्ठन्तु। शरीरस्य जागरूकतया सह श्वासप्रश्वासम् अनुभवन्तु। भुजङ्गासनम्। भुजङ्गः इत्यस्य अर्थः सर्पः। पूर्वावधानम्। हर्निया रोगेण वा उदरव्रणरोगेण वा पीडिताः जनाः एतत् आसनं न कुर्वन्तु। मकरासनेन आरभेत। अधुना पादद्वयं संयोजयन्तु। पुरतः हस्तौ आकर्षयन्तु। करतलौ वक्षस्य समीपं कुर्वन्तु। कूर्परौ च शरीरस्य समीपमेव स्थापयन्तु। श्वासम् अन्तः नयन्तु। मेरुदण्डात् विवर्त्य शिरः वक्षस्थलं च नाभिक्षेत्रपर्यन्तम् उत्थापयन्तु। कूर्परौ समानान्तरं धारयन्तु। अस्याम् अन्तिमस्थितौ 3 5 श्वसनानि यावत् शरीरस्य जागरूकतया सह सन्तिष्ठन्तु। निःश्वसन्तः शिरः अधः आनयन्तु। चिबुकं च भूमौ स्थापयन्तु। मकरासने विश्रम्यताम्। शलभासनम्। शलभ इत्यस्य अर्थः विशेषकीटप्रकारः। पूर्वावधानम्। कटिभागस्य अधोवर्तिनी अतिवेदना, पेप्टिक अल्सर, हर्निया चेति अथवा हृदयरोगेण पीडिता जनाः एतत् आसनं न कुर्वन्तु। मकरासनेन आरभेत। अधुना पादद्वयं संयोजयन्तु। हस्तद्वयं शरीरस्य पार्श्वे कृत्वा करतलौ भूमौ धारयन्तु। निःश्वासं कृत्वा पादौ जानुनी विनेव आवर्त्य भूमितः उपरि उत्थापयेत्। जानुभ्यां न नमयित्वा अस्मिन् स्थाने 3 5 श्वासपर्यन्तं तिष्ठन्तु। निःश्वासं कृत्वा पादौ अधः आनयन्तु। मकरासने विश्रामं कुर्वन्तु। सेतुबन्धासनम्। सेतुः अर्थात् तटयोः उपरि निर्मितः मार्गः। पूर्वावधानम्। उदरव्रणेन हर्निया वा रोगेण पीडितः जनः आसनम् इदं न कुर्यात्। पृष्ठे विश्रमेण शयनं कुर्वन्तु। पादौ संयोजयन्तु। करतलानां दिक् भूमौ प्रति भवेत्। जानुभ्यां 2 पादौ नमयित्वा पार्श्वीं नितंब समीपे आनयन्तु। सौविध्यानुसारं गुल्फौ अपि धारयन्तु।
एकं निश्वासं स्वीकुर्वन्तु। शनैः शनैः नितम्बं कटिं च यथाशक्ति उच्चैः उत्थाप्य सेतुसदृशे स्थाने आनयन्तु। अस्मिन् स्थाने 3 तः 5 श्वासपर्यन्तं तिष्ठन्तु। निश्वासं शनैः नितम्बात् अधः कृत्वा पादौ ऋजुं कुर्वन्तु। विश्रम्यताम्। उत्तानपादासनम्। अत्र उत्तानस्य अर्थः उत्थानार्थं पादः चरणः। पूर्वावधानं। तीव्राततिग्रस्तः जनः एकैकं पादं प्रयुज्य एतत् व्यायामं कुर्यात्। पृष्ठे विश्रम्भेण शयनं कुर्वन्तु। उभौ पादौ संयोजयन्तु। हस्तौ पार्श्वे कृत्वा स्थापयित्वा च करतलौ भूमौ स्थापयन्तु। निश्वासं कुर्वन्तु। जानुभ्यां न नमयित्वा पादौ यावत् अङ्गुलीनाम् अग्राणि न पश्यन्ति तावत् उत्थापयन्तु। 3 तः 5 श्वासपर्यन्तं शरीरस्य जागरूकतया सह अस्मिन् स्थाने तिष्ठन्तु। निश्वासं कृत्वा शनैः शनैः पादौ अधः कृत्वा भूमौ स्थापयन्तु। विश्रम्यताम्। अर्धहलासनम्। अर्धहल इत्यस्य अर्थः भूमिं खनति कृषिसाधनम्। पूर्वावधानम्। उदरक्षत हर्निया कटिवेदना पीडितः जनः एतद् आसनं न कुर्यात्। पृष्ठे विश्रम्भेण शयनं कुर्वन्तु। उभौ पादौ संयोजयन्तु। हस्तौ पार्श्वे कृत्वा स्थापयित्वा च तालुकौ भूमौ स्थापयन्तु। निश्वासं कृत्वा जानुनी न मोचयित्वा शनैः शनैः पादौ उत्थाप्य भूमौ 90 अंशकोणे आनयन्तु। नितम्बतः स्कन्धपर्यन्तं शरीरं ऋजुं स्थापयन्तु। 3 तः 5 श्वासपर्यन्तं शरीरस्य जागरूकतया सह अस्मिन् स्थाने तिष्ठन्तु। निश्वासं कृत्वा शिरः न उत्थाप्य शनैः शनैः पादौ अधः आनयन्तु। विश्रम्यताम्। पवनमुक्तासनम्। पवनः अर्थात् वायुः, मुक्तः विमुक्तः। पूर्वावधानम्। उदराघात हर्निया साइटिका तीव्र पृष्ठ वेदनाभिः पीडितः जनः एतत् व्यायामं न कुर्यात्। पृष्ठे विश्रमेण शयनं कुर्वन्तु। उभौ पादौ संयोजयन्तु। हस्तौ पार्श्वे स्थापयित्वा भूमौ करतलौ स्थापयन्तु। जानुभ्यां पादौ मोचयन्तु। निश्वासं कृत्वा उरुजानुभ्यां वक्षसमीपे आनयन्तु। निश्वासं कृत्वा हस्तयोः अङ्गुलीः संगृह्य जानुभ्याम् अधः द्वयोः पादयोः दृढतया धारयन्तु। निश्वासं कृत्वा शिरः स्कन्धौ च उत्थाप्य जान्वोः मध्ये हनुमत्पादं स्थापयितुं प्रयतस्व। अस्मिन् स्थाने 3 तः 5 श्वासपर्यन्तं तिष्ठन्तु। निश्वासं कुर्वन्तः शिरः भूमौ आनयन्तु। निश्वासं कृत्वा पादौ भूमौ च पुनः आनयन्तु। पृष्ठे शयनं कृत्वा विश्रामं कुर्वन्तु। शवासनम्। शव इत्यस्य अर्थः मृतशरीरम्। पृष्ठे विश्रम्भेण शयनं कुर्वन्तु। पादौ प्रसारयन्तु। बाहू शरीरस्य पार्श्वे एव स्थापयन्तु। तालयोः ऊर्ध्वमुखं कृत्वा नेत्राणि निमीलितानि कुर्वन्तु। समग्र शरीरस्य विषये अवगतः सन् विश्रामं कुर्वन्तु। श्वासः दीर्घः गम्भीरः लयात्मकः च भवतु। श्वासस्य मन्दताम् अनुभवन्तु। यावत् भवन्तः ऊर्जां विश्रमं च न प्राप्नुवन्ति तावत् एतस्मिन् एव स्थाने तिष्ठन्तु। पुनः आगन्तुं शिरः उपरि बाहुः ऋजुं कृत्वा शनैः शनैः पादौ संयोजयन्तु। दक्षिणं वा वामं वा भ्रमणं कुर्वन्तु। हस्तयोः साहाय्येन विश्रामदायी मुद्रायाम् उपविशन्तु। कपालभाति। कपालः इत्यस्य अर्थः भवति शिरः। भाति अर्थात् शुद्धिः। पूर्वावधानम्। हृदयरोग, मिर्गी, हर्निया, जठल व्रणादि रोगेषु मासिक धर्मकाले वा एतत् आसनं न कर्तव्यम्। कस्मिन्नपि विश्रामदायिने स्थाने उपविशन्तु।
मेरुदंडम शिरः चरिजुं कृत्वा नेत्राणि निमील्य स्थापयन्तु। ज्ञानमुद्रायां जान्वोः उपरि हस्तौ स्थापयन्तु। गभीरं निश्वासं गृहीत्वा श्रोणिपूरणं वक्षस्थलस्य विस्तारं च अनुभवन्तु। नासिकाद्वारा प्रविश्य वक्षस्थलं पूरयन्तं निश्वासम् अनुभवन्तु। उदरस्नायुषु आपीडं दत्त्वा निश्वासं कुर्वन्तु। निष्क्रियरूपेण श्वसन्तु। अधुना 20 आवृत्तिभिः कपालभातीयाः प्रथम परिक्रमायाः आरम्भं कुर्वन्तु। दीर्घं निश्वासं गृहीत्वा विश्रमं कुर्वन्तु। इदं कपालभातिचक्रम् एकम्। अधुना 20 पुनरावृत्तिभिः सह 2 अपि क्रमौ एतत् कार्यं कुर्वन्तु। प्राणायामः नाडीशोधनं वा अनुलोम विलोम प्राणायामः। कस्मिन्नपि विश्रामदायिनी स्थाने उपविशन्तु। श्वसनं गभीरं नियमितं नियन्त्रितं च भवेत्। मेरुदण्डं शिरः चरिजुं कृत्वा नेत्राणि निमील्य स्थापयन्तु। गभीरश्वासेन शरीरं शिथिलं कुर्वन्तु। ज्ञानमुद्रायां वामजानौ वामतलं स्थापयन्तु। प्राणायाम मुद्रां दक्षिणहस्तेन सन्धारयेत्। तर्जनीं मध्यमाङ्गुलिं च एवं मोचयन्तु। दक्षिणनासिकां दक्षिणाङ्गुष्ठेन पिधाय अधुना वामनासिकाद्वारा निश्वासं कुर्वन्तु। स्वशरीरे जीवनरूपेण प्राणस्य गतिम् अनुभवन्तु। ततः वामनासाच्छिद्रं वलयाङ्गुलेन अल्पाङ्गुलेन च पिधाय दक्षिणनासिकाद्वारा निश्वासं निष्कासयन्तु। अधुना दक्षिणनासिकाद्वारा निश्वासं कृत्वा अंगुष्ठेन दक्षिणनासिकाच्छिद्रं पिधाय वामनासिकाद्वारा निश्वासं कुर्वन्तु। इति नाडीशोधन प्राणायामस्य एकचक्रम्। 4 अधिकानि चक्राणि पूर्णानि कुर्वन्तु। शीतली प्राणायामः। पूर्वावधानम्। कफ शीत कवच रोगेण पीडितः जनः एतत् प्राणायामं न कुर्यात्। कस्मिन्नपि विश्रमदायिनी स्थाने उपविशन्तु। मेरुदण्डं शिरः चरिजुं कृत्वा नेत्राणि निमील्य स्थापयन्तु। ज्ञानमुद्रायां जानौपरि हस्तौ स्थापयन्तु। पार्श्वतः जिह्वया कुञ्चयित्वा नालिकाकारं कुर्वन्तु। जिह्वया निश्वासं कुर्वन् यथाशक्ति फुफ्फुसेषु वायुं पूरयित्वा जिह्वां मुखस्य अन्तः गृहीत्वा मुखं पिदधातु। नासिकाद्वयेन शनैः शनैः निश्वासं कृत्वा निश्वासं प्रति ध्यानं स्थापयन्तु। इति शीतली प्राणायामस्य एक परिक्रमा। एतत् 4 वारं पुनः कुर्वन्तु। भ्रामरी प्राणायामः। कस्मिन्नपि विश्रामदायिनी स्थाने उपविशन्तु। मेरुदण्डं शिरः चरिजुं कृत्वा नेत्राणि निमील्य स्थापयन्तु। ज्ञानमुद्रायां जान्वोः उपरि हस्तौ स्थापयन्तु। नासिकाभ्यां गभीरं निश्वासं गृह्णन्तु। नियन्त्रितरूपेण गभीरं भ्रमरसदृशेन गुञ्जनशब्देन च निश्वासं कुर्वन्तु। एकवारं पुनः कुर्वन्तु। अधुना षण्मुखी मुद्रया सह भ्रामरी प्राणायामस्य अभ्यासं कुर्वन्तु। तर्जनीयया नेत्राणि पिधाय मध्याङ्गुलिं नासिकाभ्यां समानान्तरं स्थापयन्तु। ऊर्ध्वाधरे वलयाङ्गुलिम्, अधोष्ठस्य अधः च लघु अङ्गुलिं स्थापयन्तु। अंगुष्ठाभ्यां कर्णद्वयं पिधाय गभीरं निश्वासं स्वीकुर्वन्तु। नियन्त्रितरूपेण गहनेन भ्रमरसदृशेन गुञ्जनेन सह निश्वासं कुर्वन्तु। एकवारं पुनः कुर्वन्तु। ध्यानम्। कस्मिन्नपि विश्रामदायिनी स्थाने उपविशन्तु।
ज्ञानमुद्रायां जान्वोः उपरि हस्तौ स्थापयन्तु, नेत्रे निमील्य अधुना ध्यानमुद्रां कुर्वन्तु, मुखं च किञ्चित् उत्थापयन्तु। विशेषतः कस्मिन्नपि विषये ध्यानं न दत्त्वा केवलं भ्रूभङ्गयोः मध्ये लघुतया ध्यानं दत्त्वा श्वसनस्य विषये जागरूकाः भवन्तु। श्वासः स्वतन्त्रतया प्रवाहयन्तु, केवलं प्रवाहम् अनुभवन्तु। यदि सम्भवम् अस्ति चेत् तर्हि पूर्वकल्पनाः त्यक्तुं प्रयतेरन् इति। आगच्छन्तु, प्रतिज्ञां कुर्मः। अहं सर्वदा मम मनः सन्तोलितावस्थायां स्थापयितुं प्रतिबद्धः अस्मि। केवलम् अस्याम् अवस्थायां मम वृद्धिः स्वस्य पूर्णक्षमताम् अवाप्नोति। अहं स्वस्य, स्वकुटुम्बस्य, मम कार्यस्थले समाजस्य, विश्वस्य च शान्तिं, स्वास्थ्यं, सामञ्जस्यं च प्राप्तुं प्रयतिष्ये। तदर्थं प्रतिबद्धः अस्मि। प्रवर्धनार्थं मम कर्तव्यं निर्वाहयिष्यामि। योगाभ्यासस्य समाप्तिः शान्तिपाठेन वा सार्वत्रिक प्रार्थनया वा भविष्यति। सर्वेषां शान्ति समृद्ध्यर्थम्।